विनेत्रम् हरिहर विधि शीर्षम् अश्वनी कर्ण युग्मम् नव मणिकृत माला नूपुर दिव्यरत्रम् स्फटिक धवल गात्रम् वृक्षराजम् नमामि नंदिकेश्वराय महासत्पुरुषाय महे दक्षिणाय महे तन्मानन्दप्रदायाः ध्यायामि ध्यानं तप्यामि पतिनिर्वेणि अवाहयामि नवरत्नाय च सिंहासनं शिवेन वदता गिरिसाक्षा वदामसे यथा न सर्वमित्यगर हेष्पकं सुमना असत् अद्य वानरजवश्च प्रलवोदायज्ञाविषतो अहेपुंसर्पाः जम्भयन् सर्वास्तयानुधान्यः असव्यस्थाम्रभृष्टमङ्गलः जयते भागमुद्राः रितेश लाली रितेश अंदर अंदर कल अंदर कल पड़े Sí.
ఏమంటారు
చేతిలో పూలున్న చేతిలో